श्री गुरुचरणकमलेभ्यो नमः। श्री गणेशाय नमः। श्री शाम्ब सदाशिवाय नमः। अथ शिव षडक्षर स्तोत्रमन्त्रस्य ओंकारबिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैव ओंकाराय नमो नमः। नमन्त ऋषयो देवा नमन्त सरसां गणा नरा नमन्ति देवेशं नकाराय नमो नमः। महादेवं महात्मानं महाध्यानं परायणं महापापहरं देवं मकाराय नमो नमः। शिवं शान्तं जगन्नाथं लोकानुग्रहकारकं शिवमेकपदं नित्यं शिकाराय नमो नमः। वाहनं वृषभो यस्य वासुकी कण्ठभूषणं वामे शक्तिधरं देवं वकाराय नमो नमः। यत्र यत्र स्थितो देवा सर्वव्यापी महेश्वरा यो गुरु सर्वदेवानां यकाराय नमो नमः। षडक्षरमिदं स्तोत्रं या पठे शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सामोदते। ॐ इति श्री रुद्रयामारे उमा महेश्वर संवादे शिव षडक्षर स्तोत्रं संपूर्णः।